श्री भास्कर स्तुतिः। त्वं भानो जगतश्चक्षुस्त्वमात्मा सर्वदेहिनां त्वं योनिः सर्वभूतानां त्वमाचारः क्रियावतां त्वं गतिः सर्वसाङ्ख्यानां योगिनां त्वं परायणम् अनावृतार्गलद्वारं त्वं गतिस्त्वं मुमुक्षतां त्वया सन्धार्यते लोकस्त्वया लोकः प्रकाश्यते त्वया पवित्रे क्रियतेर्निर्व्याजं पाल्यते त्वया त्वामुपस्थाय काले तु ब्राह्मणा वेदपारगाः स्वशाखाविहतैर्मन्त्रे रचन्त्यसि गणार्चितं तव दिव्यं रथं यान्त मनुयान्ति वरार्थिनः सिद्धचारणगन्धर्व यक्षगुह्यकपन्नगाः त्रयस्त्रिश्च वै देवास्तथा वैमानिका गणाः सोपेन्द्राः समहेन्द्राश्चत्वा मिष्टवा सिद्धमागताः उपयान्त्यर्चयित्वा तु त्वां वै प्राप्तमनोरथाः दिव्यमन्दारमालाभिस्तूर्णं विद्याधरोत्तमाः गुह्याः पितृगणा सप्त ये दिव्या ये च मानुषाः ते पूजयित्वा त्वामेव गच्छन्त्यासु प्रधानतां वसवो मरुतो रुद्रा ये च साध्या मरीचिपाः वालखिल्यादया सिद्धा श्रेष्ठत्वं प्राणिनां गताः स ब्रह्मकेषु लोकेषु सप्तस्त्वप्यखिलेषु च न तद्भूतमहं मन्ये इदर्कादतिरिच्यते सन्ति चान्यानि सत्त्वानि वीर्यवन्ति महान्ति च न तु तेषां तथा दीप्तः प्रभावो वा यथा तव ज्योतिंसि त्वयि सर्वाणि त्वं सर्वज्योतिषां पतिः त्वयि सत्यं च सत्त्वं च सर्वे भावाश्च सात्विकाः त्वत्तेजसा कृतं चक्रं सुनाभं विश्वकर्मणा देवारीणां मदो येन नासिता सार्गधन्वना त्वमादायांशुभिस्तेजो निदाघे सर्वदेहिनां सर्वोषधिरसानां च पुनर्वर्षासु मुञ्चसि तपन्त्यन्ये दहन्त्यन्ये गर्जन्त्यन्ये तथा गणाः विद्योतन्ते प्रवर्षन्ते तव प्रावृषिरश्मयः न तथा सुखयत्यग्निर्न प्रावारा न कम्बलाः शीतवातार्दितं लोकं यथा तव मरीचयः त्रयोदश द्वीपवतीं गोभिर्भासयसे महिं त्रयाणामपि लोकानां हितायैकः प्रवर्तसे तव यद्युदयो न स्यात् दन्दं जगद्दिदं भवेत् न च धर्मार्थकामेषु प्रवर्तेरन्मनीषिणः आधान् पशुबन्धेष्ठे मन्त्रयज्ञतपः क्रियाः तत्प्रसादादवाप्यन्ते ब्रह्मक्षत्रविषां गणैः यदहर्ब्रह्मणा प्रोक्तं सहस्रयुगसंमितं तस्य त्वमादिरन्तश्च कालज्ञः परिकीर्तितः मनूनां मनुपुत्राणां जगतो मानवस्य च मनवन्तराणां सर्वेषामीश्वराणां त्वमीश्वरः संहारकालसम्प्राप्ते तव क्रोधे विनिःसृतः संवर्तकाग्निस्त्रैलोक्यं भस्मीकृत्यावतिष्ठते त्वदीधीति समुत्पन्ना नानावर्णा महागणाः सैरावताः सास्नयः कुर्वन्त्या भूतसमप्लवम् कृत्वा द्वादशधात्मानं द्वादशादित्यदां गतः। संहृत्य कर्णवं सर्वं त्वं शोषयसि रश्मिभिः। त्वामिन्द्रमाहुस्त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनः सूक्ष्मं प्रभुस्त्वं ब्रह्म शाश्वतम्। त्वं हंसा सविता भानु रंसुमाले व्रसाकपिः विवस्वान्मिहिरापूषा मित्रो धर्मस्तथैव च। सहस्ररश्मिरादित्यस्तपनस्त्वं भगवां पतिः मार्तण्डोऽर्कोग्रविः सूर्या शरण्यो दिनकृत्यथा। दिवाकरः सप्तसप्तिर्धामकेशी विरोचनः आसुगामी तमुघ्नश्च हरिताश्वश्च कृत्यसे। सप्तम्यामथवा षष्ट्यां भक्त्या पूजां करोति यः अनिर्विणो नहंकारी तं लक्ष्मीं भजते नरम्। न तेषामापदा सन्ति नादयो व्याधयस्तथा ये तवानन्यमनसः कुर्वन्त्यर्चनवन्दनम्। सर्वरोगैर्विरहिताः सर्वपापविवर्जिताः त्वद्भावभक्त्या सुखिनो भवन्ति चिरजीविनः। त्वं नमापन्नकामस्य सर्वातिथ्यं चिकीर्षतः अन्नमन्नपते दातु मभिता श्रद्धयार्हसि। ये च तेऽनुचराः सर्वे पादोपान्तं समाश्रिताः। माठरारुणदण्डाध्यास्तास्तान् वन्दे शनि शुभान्। शुभया सहिता मैत्री याश्चान्या भूतमातरः ताश्च सर्वा नमस्यामि पातुं मां शरणागतम्। इति भास्करस्तुतिः सम्पूर्णम्।